श्रीमद् रामायणे सुन्दरकाण्डे 12 सर्गः। सतस्य मध्ये भवनस्य मारुतिः लतागृहान् चित्रगृहान् निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुकः। न चैव तां पश्यति चारुदर्शनां स चिन्तयामास ततो महाकपिः। प्रियाम् अपश्यन् रघुनन्दनस्य तां ध्रुवं न सीता द्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली। सा राक्षसानां प्रवरेण जानकी स्वशीलसंरक्षणतत्परा सती। अनेन नूनं प्रतिदुष्टकर्मणा हता भवेत् आर्यपते वरे स्थिता। विरूपरूपा विकृता विवर्चसो महानना दीर्घविरूपदर्शनाः। समीक्ष सा राक्षसराजयोषितो भयात् विनष्टा जनकेश्वरात्मजा। सीतामदृष्ट्वा ह्यनवाप्य पौरुषं विहृत्य कालं सह वानरैश्चिरं। न मेऽस्ति सुग्रीवसमीपगा गतिः सुदीक्ष्णदण्डो बलवान् च वानरः। दृष्टमन्तःपुरं सर्वं दृष्टा रावणयोषितः। न सीता दृश्यते साध्वी वृथा जातो मम श्रमः। किं नु मां वानराः सर्वे गतं वक्ष्यन्ति सङ्गताः। गत्वा तत्र त्वया वीर किं कृतं तत्वदस्व नः। अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां। ध्रुवं प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने। किं वा वक्ष्यति वृद्धश्च जाम्बवान् अङ्गदश्च सः। गतं पारं समुद्रस्य वानराश्च समागताः। अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखम्। अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। करोति सफलं जन्तोः कर्म यत्तत् करोति सः। तस्मात् अनिर्वेदकरं यत्नं चेष्टेऽहमुत्तमम्। भूयस्तावत् विचेष्यामि न यत्र विचयकृतः। अदृष्टां च विशेष्यामि तेषान् रावणपालितान्। आपानशाला विचिताः तथा पुष्पगृहाणि च चित्रशाला च विचिता। भूयः क्रीडागृहाणि च निष्कुटान्तररद्या च विमानानि च सर्वशः। इति संचिन्त्य भूयोऽपि विचेतुम् उपचक्रमे। भूमिगृहान् चैत्यगृहान् गृहादिगृहकानपि उत्पदन् निष्पदं चापि तिष्ठन् गच्छन् पुनः पुनः। अपावृण्वं च द्वाराणि कपाटान्यवगाढयन्। प्रविशन् निष्पदं चापि प्रपदन्नुत्पदन्नपि। सर्वमप्यवकाशं स विचचार महाकपिः। चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते। रावणान्तःपुरे तस्मिन् यं कपिर्न जगाम सः। प्राकारान्तररत्या च वेदिका चैत्यसंश्रयाः। दीर्घिका पुष्करिण्यश्च सर्वं तेनावलोकितं। प्राकारान्तरात्या च वेदिका चैत्यसंश्रयाः। दीर्घिका पुष्करिण्यश्च सर्वं तेनावलोकितं। राक्षस्यो विविधाकारा विरूपा विकृतास्तदा। दृष्टा हनुमता तत्र न तु सा जनकात्मजा। रूपेण प्रतिमालोके वरा विद्याधरस्त्रियः। दृष्टा हनुमता तत्र न तु राघवनन्दिनी।
नागकन्यावरारोहाः पूर्णचन्द्रनिभाननाः दृष्टा हनुमता तत्र न तु सीता सुमध्यमा प्रमथ्य राक्षसेन्द्रेण नागकन्या बलादृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपश्यंस्तां महाबाहुः पश्यं चान्यावरस्त्रियः विषसादमुहुर्धीमान् हनुमान् मारुतात्मजः उद्योगं वानरेन्द्राणां प्लवनं सागरस्य च व्यक्तं वीक्ष्यानिलसुतः चिन्तां पुनरुपागमत् अवतीर्य विमानाच्च हनुमान् मारुतात्मजः चिन्ताम् उपजगामाथ शोकोपहतचेतनः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 12th सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।